कर्तुम् नेच्छसि यन्मोहात् नेच्छसि यन्मोहात् करिष्यस्य तत् करिष्यस्य वशोऽपि तत् स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुम् नेच्छसि यन्मोहात् करिष्यस्य वशो पि तत् कर्तुम् नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् स्वभावजेन कोन्तेय इवस्वेन कर्मणा कर्तुम् मेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् स्वभावजेन निबद्धस्वेन कर्मणा कर्तुम् एच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्